श्रीगुरुभ्यो नमः। हरिः ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं कन्दर्पजनकापाङ्गवीक्षणायै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 4 अध्याயம் 21 वसुदेव। ओं नमः चण्डिकायै। व्यासोवाच अतः काले तु सम्प्राप्ते देवकी देवरूपिणी गर्भं ददार विधिवत् वसुदेवेन संगता पूर्णे अथ दशमे मासे सुषुवे सुतमुत्तमं रूपावयवसम्पन्नं देवकी प्रथमं यदा ददाह वसुदेवस्तां सत्यवाक्यानुमोदितः भावित्वा च महाभागो देवकीं देवमातरं वरोरुसमयं मे त्वं जानासि स्वसुतार्पणे मोचिता त्वं महाभागो शपथेन मया तदा। इमं पुत्रं सुखे शान्ते दास्यामि भ्रातृसूनवे विचित्रकर्मणां पाको दुर्गेयो ह्यकृतात्मभिः सर्वेषां किल जीवानां कालपाशानुवर्तिनां भोक्तव्यं स्वकृतं कर्म शुभं वा यदि वा शुभं प्रारब्धं सर्वतैवात्र जीवस्य विधिनिर्मितं। देवक्युवाच स्वामिन् पूर्वकृतं कर्म भोक्तव्यं सर्वथा नृभिः तैस्तपोभिर्दानैः वा किं न याति क्षयं हि तत् लिखितो धर्मशास्त्रेषु प्रायश्चित्तविधिर्नृपः पूर्वार्जितानां पापानां विनाशाय महात्माभिः ब्रह्मः हेमः तथा कृत्वा नरपापान् मुच्यते वा नघ विगीतवचनास्ते किं मुनयस्तत्त्वदर्शिनः याज्ञवल्क्यादयः सर्वे धर्मशास्त्रप्रवर्तकाः भवितव्यं भवेत्येव यद्येवं निश्चय प्रभो आयुर्वेदसमित्यैव मन्त्रवादा तथा किल उद्यमस्तु वृथा सर्वमेवं चेद्दैव निर्मितं भवितव्यं भवत्येव प्रवृत्तिस्तु निरर्थिका अग्निष्टोमादिकं व्यर्थं नियतं स्वर्गसाधनं यदा तदा प्रमाणं हि वृथैव परिभाषितं वितते तत्प्रमाणे तु धर्मोच्छेदकृतो न हि उद्यमे च कृते सिद्धिः यथायं बालकक्षेमं प्राप्नोति मम पुत्रकः मिथ्या यदि प्रकर्तव्यं वचनं शुभमिच्छता न तत्र दूषणं किञ्चित् प्रवदन्ति मनीषिणः। वसुदेवोवाच निशामय महाभागो सत्यमेतत् ब्रवीमि ते उद्यमः खलु कर्तव्यः फलं दैववशानुकं त्रिविधानीह कर्माणि संसारेऽत्र पुराविदः प्रवदन्तीह जीवानां पुराणेष्वागमेषु च संचितानि च जीर्णानि प्रारब्धानि सुमध्यमे वर्तमानानि वामोरु त्रिविधानीह देहिनां शुभाशुभानि कर्माणि बीजभूतानि यानि च बहुजन्मसमुत्थानि काले तिष्ठन्ति सर्वथा। स्वर्गं वा नरकं वापि प्राप्नोति स्वकृतेन वै दिव्यं देहं च सम्प्राप्य यातनादेहमर्तजं पुनक्ति विविधान् भोगान् स्वर्गे वा नरके तवा भोगान्ते च यदोत्पत्तेः समयस्तस्य जायते लिङ्गदेहेन सहितं जायते जीवसंहितं तदैव सञ्चितेभ्यश्च कर्मभ्यः कर्मभिः पुनः योजयत्येव तं कालं कर्माणि प्राकृतानि च देहेनानेन भाव्यानि शुभानि चाशुभानि च प्रारब्धानि च जीवेन भोक्तव्यानि सुलोचने प्रायश्चित्तेन नश्यन्ति वर्तमानानि भामिनि सञ्चितानि तथैवाशु यथार्थं विहितेन च तेनायं ते कुमारो वैदेयः कंसाय सर्वथा न मिथ्यावचनं मेस्ति लोकनिन्दापि दूषितम् अनित्येऽस्मिंस्तु संसारे धर्मसारे महात्मनां दैवादीनं हि सर्वेषां मरणं जननं तथा तस्माच्चोको न कर्तव्यो देहिना हि निरर्थकः सत्यं यस्य गतं कान्ते वृथा तस्यैव जीवितम् इह लोके लोको
गतो यस्मात् परलोक कुतस्ततः अतो देहि सुतं सुभ्रू कंसाय प्रददाम्यहं सत्यसंस्तरणाद् देवी शुभमग्रे भविष्यति कर्तव्यं सुकृतं भुंभिः सुखे दुःखे सति प्रिये व्यासोवाच वसुदेवोऽपि धर्मात्मा आदाय स्वसुतं शिशुं जगाम कंससदनं मार्गे लोकैरपिष्टुतः लोकावूचुः पश्यन्तु वसुदेवं भो लोका एवं मनस्विनीं स्ववाक्यमनुरुद्ध्यैव बालमादाय यात्यसौ मृत्युवेतादुकामोद्य सत्यवागनसूयकः सफलं जीवितं चास्य धर्मं पश्यन्तु चाद्भुतं यः पुत्रं याति कंसाय दातुं कालात्मनेऽपि हि व्यासोवाच इति संस्तूयमानस्तु प्राप्तः कंसालयं नृप तदा वस्मै कुमारं तं जातमात्रं ममानुषं कंसोऽपि विस्मयं प्राप्तो दृष्ट्वा धैर्यं महात्मनः गृहीत्वा बालकं प्राह मम मृत्युर्न चायं वै गिरा प्रोक्तश्च चाष्टमः न हन्तव्यो मया कामं बालोऽयं यातु ते गृहम् अष्टमस्तु प्रदातव्यस्त्वया पुत्रो महामते इत्युक्त्वा वसुदेवाय दधावाशुकलशिशुं गच्छ त्वयं गृहे बालः क्षेमं व्याहृतवान् नृपः तमादाय तदा शौरिः जगाम स्वगृहं मुदा कंसोऽपि सचिवानाः वृथा किं घातये शिशुम् अष्टमा देवकी पुत्रान् मम मृत्युरुदाहृतः अथ किं प्रथमं बालं हत्वा पापं करोम्यहं साधु सात्विति देप्युक्त्वा संस्थिति मन्त्रिसत्तमाः विसर्जितास्तु कंसेन जग्मुस्ते स्व अभ्युत्थानार्घ्यपाद्यादे चकारोग्रसुतस्तदा पप्रच्छ कुशलं राजा तत्र गमनकारणं नारदस्तं तदोवाच स्मितपूर्वं मिदं वचः कंस कंस महाभाग गतोऽहं हेमपर्वतं तत्र ब्रह्मादयो देवा मन्त्रं चक्रु समाहिताः देवक्यां वसुदेवस्य भार्यायां सुरसत्तमः वदार्थं तव विष्णुश्च जन्म चात्र करिष्यति तत् कथं न हतः पुत्रः त्वया नीतिं विजानता कंसोवाच अष्टमं च गनिषेऽहं मृत्युं मे देवभाषितं नारदोवाच न जानासि नृपश्रेष्ठ राजनीतिं शुभाशुभां मायाबलं च देवानां न त्वं वेत्सि सम्मेलनक्रियायां तु सर्वे ते ह्यष्टमा स्मृताः मूर्घस्त्वमरि सन्ध्यागः कृतोऽयं जानता त्वया इत्युक्त्वा शुगत श्रीमान् नारदो देवदर्शनः गतेत नारदे कंसः समाहूयातपालकं भाषाणे बोधयामास सुखं प्राप च मन्दतीः इति श्रीमद्देवी भागवतमहापुराणे अष्टादशसहस्रयां संहितायां चतुर्थस्कन्धे कंसेन देवकी प्रथमपुत्रवधवर्णनं नामैकविंशोऽध्यायः। ओं श्रीजगदम्बार्पणमस्तु।